अभिवादये अहमस्मि गवीषद् द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। विकसित भारतं जी रामजी इत्याख्यं विधेयकं विधित्वेन परिणतं। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या कृतवती अनुमोदनं। ग्रामीणवृत्तिप्रत्याभूतिः समेध्य सपादैकशतं दिनात्मिकी संवृत्ता। शान्तिविधेयकं समेत्य विधिद्वयम् इतोपि अङ्गीकृतं गतम्। महाराष्ट्रे स्थानीय निकाय निर्वाचने भाजपा दलस्य नेतृत्वयुतेन महायुतिसंघटनेन 88,200 पदेषु 7,200 पदानि जितानि। प्रधानमंत्री मोदी उक्तवान् प्रशासनं प्रत्येकं नागरिकस्य आकांक्षाः पूरयितुमस्ति प्रतिबद्धम्। पूर्ववर्तिने उत्तरप्रदेशाय बिहारराज्याय च घननिहारस्य ऋतुविभागीया अद्यतनीया संचेतना। 10 राज्येभ्यः विज्ञापिता पीतवर्णीया संचेतना। ट्रम्प इत्यस्य विशेषदूतेन फ्लोरिडा इत्यत्र यूक्रेन शान्तिवार्तायाः अनन्तरं वक्तव्यं प्रकाशितं। रशिया देशः शान्तेः कृतः सर्वथा प्रतिबद्धः। रशिया संयुक्तराज्य अमेरिका प्रतिनिधीनाम् अभवत् वार्ता। महिला क्रिकेट प्रतिस्पर्धायां भारतेन प्रथमायां T20 श्रृंखलायां श्रीलंकादलम् 8 स्तोभैः पराजितम्। पञ्चस्पर्धान्वितायाम् एतस्यां श्रृंखलायाम् 1-0 इत्यङ्कान्तरालेन भारतेन अग्रत्वं स्थापितम्। प्रधानमंत्री नरेंद्र मोदी असम राज्यस्य डिब्रूगढ़ जनपदस्थिते नामरूपनगरे यूरिया इत्येतस्य रासायनिकोर्वरकसम्बद्धस्य केन्द्रस्य भूमिपूजनम् अकरोत्। एतत् हि केन्द्रम् आगामिनि काले 1,610,000,000 व्ययेन निर्मितं भविष्यति। तावत् अस्य केन्द्रस्य क्षमता प्रतिवर्षं 7.12 लाख मीट्रिक टन मिता भविष्यति इति अवधातव्यम्। BVFCL इत्येतस्य एतत् केन्द्रं पूर्वं पिहितं जातमासीत्, परं प्रधानमन्त्रिणः सङ्कल्पनया उर्वरकोत्पादनक्षेत्रे भारतम् आत्मनिर्भरं कर्तुं केन्द्रमेतत् पुनः सङ्कल्पितं गतम्। अनेन हि कृषकेभ्यः पर्याप्तमात्रायाम् उर्वरकस्य प्राप्तिः भवेत् इति। अत्याधुनिकसुविधान्वितम् एतत् अथ नवीनप्रविधिपरम् एतत् केन्द्रं भवेत् इति। विकसित भारत के निर्माण में देश के किसानों की, यहां के अन्नदाताओं की बहुत बड़ी भूमिका है। इसलिए हमारी सरकार किसानों के हितों को सर्वोपरि रखते हुए दिन रात काम कर रही है। यहां आप सभी को किसान हितैषी योजनाओं का लाभ दिया जा रहा है। कृषि कल्याण की योजनाओं के बीच ये भी जरूरी है कि हमारे किसानों को खाद की निरंतर सप्लाई मिलती रहे। आने वाले समय में ये यूरिया कारखाना ये सुनिश्चित करेगा। इस फर्टिलाइजर प्रोजेक्ट पर करीब 11,000 करोड़ रुपए खर्च किए जाएंगे। यहां हर साल 12 लाख मैट्रिक टन से ज्यादा खाद बनेगी। जब उत्पादन यही होगा तो सप्लाई तेज होगी। तत्रैव प्रधानमंत्री कांग्रेस दलस्य नीतिः निन्दितवान्। असौ तत्र उक्तवान् यत् एकस्मिन् समये नामरूपनगरस्य इदम् उर्वरकसंयन्त्रं कृष्युत्पादकेभ्यः महत्वपूर्णं केन्द्रमासीत्, परं च कांग्रेस दलस्य अनवधानेन तत्सम्बद्धाः कृषकाः प्रभाविताः अभवन्। परिणामतः च कृषकाणाम् आये नैयून्यम् आगतम् इति।
ततः पूर्व प्रधानमंत्री नरेंद्र मोदी गुवाहाटी स्थित स्मारके असमान्दोलने हुतिङ्गतेभ्यः वीरेभ्यः श्रद्धाञ्जलिम् अर्पितवान्। अथ वीरभटैः कृतं वीरकार्यमपि नमस्कृतवान्। एतस्य स्मारकस्य निर्माणं 1970-1990 वर्षे जातमासीत्। असमान्दोलनावधौ वीरगतिप्राप्तानां वीरभटानां स्मृतौ एतस्य निर्माणं कृतम्। तत्र स्थिता एका दीर्घा अस्ति, यस्याः अवलोकनमपि प्रधानमन्त्रिणा कृतम्। राष्ट्रपति पदासीना द्रौपदी मुर्मू वर्या विकसित भारतं जी रामजी इत्येतस्मै विधेयकाय स्वीकृतिं प्रदत्तवती। राष्ट्रपतिवर्यायाः स्वीकृतेः अनन्तरम् एतत् विधेयकं विधित्वेन प्रतिष्ठितम् अभवत्। एतः पूर्वं संसदः शीतकालिके सत्रे इदं विधेयकं पारितं जातमासीत्। एतत् विधेयकं ग्रामीणपरिवारेभ्यः 25,100 दिनानां वृत्त्यवसरप्रदानं करिष्यति। तावत् अस्य विधेयकस्य प्रयोजनं प्रतिग्रामं प्रशासकीययोजनानां प्रभावियोजनानां च लाभप्रदानमस्ति। अवधेयास्पदमस्ति यत् विकसितभारतं जी रामजी इत्येषः विधिः 2005-2000 महात्मगान्धी राष्ट्रिय ग्रामीणवृत्तिप्रत्यभूति इत्येतस्य अधिनियमस्य आधुनिकः वैधानिकगतः विधिः अस्ति। यः हि विकसितभारतपरस्य राष्ट्रियलक्ष्यस्य अनुगुणं स्थापितः अस्ति इति। केंद्रीय कृषि कृषक कल्याण मंत्री शिवराज सिंह चौहानः मनरेगा इत्याख्यम् अधिनियमं समाश्रित्य उक्तवान् यत् देशे सम्प्रसारिता विकसित भारतं जी रामजी सम्बद्धा सूचना भ्रामकी अस्ति। असौ स्पष्टीकृतवान् यत् विकसित भारत जी रामजी इत्येतत् विधेयकं मनरेगा इत्येतस्य अधिनियमस्य उन्नतरूपमस्ति, यद्धि श्रमिकेभ्यः 100 दिवसानाम् अपेक्षया 25,100 दिनानां वृत्त्यवसरप्रदानं करोति इति। लोकसभा सांसदः सुरेश कश्यपः विकसित भारतं जी रामजी इत्येषः विधिः ऐतिहासिकः संसूचितवान्। असौ कथितवान् यत् मनरेगा इत्येतस्यां योजनायां 20 वर्षाणाम् अनन्तरं परिवर्तनं जायमानमस्ति। अथ एषा योजना अपेक्षया प्रभावशालिनी जायमाना अस्ति। सहैव असौ कथितवान् यत् परिष्कृतया योजनया भ्रष्टाचारः वञ्चना च सर्वथा अपाकृतौ भवेताम् इति। महाराष्ट्रराज्ये नगरपरिषद्भ्यः अथ नगरपञ्चायतेभ्यः सञ्जातनिर्वाचनेषु भाजपा शिवसेना राष्ट्रवादी कांग्रेस पार्टी इत्येतेषां दलानां महायुतिः बृहत्तमं जनादेशं समधिगतवती। आहत्य 88,200 संख्याकेषु नगरपरिषत् नगरपञ्चायतानां निर्वाचनेषु महायुतिः 7,200 संख्याकेषु स्थानीयनिकायाध्यक्षपदेषु जयं प्राप्तवती। एतस्मिन् अवधौ प्रधानमंत्री नरेंद्र मोदी, गृहमंत्री अमित शाहः, भाजपा इत्येतस्य दलस्य अध्यक्षः जेपी नड्डा अथ भाजपा इत्येतस्य राष्ट्रीय कार्यकार्याध्यक्षः नितिन नवीनः महायुत्या प्राप्ते एतस्मिन् विजये महाराष्ट्र राज्यस्य जनतां प्रति आभारभावं प्रकटितवन्तः। पश्चिमबंगाल राज्यस्य राजधान्यां कोलकाता नगरे साइंस सिटी इत्यत्र राष्ट्रीय स्वयंसेवक संघस्य प्रमुखः मोहन भागवतः एकस्मिन् कार्यक्रमे बंगालवासिनः सम्बोधितवान्। संघप्रमुखः स्वसम्बोधने उक्तवान् यत् एतस्य अभिप्रायः अस्ति यत् हिन्दुवर्गः विशालः जायमानः अस्ति, यत् भारतदेशः विशालः जायमानः अस्ति। एतस्मादेव विश्वे दुष्टानां चिन्ता तत्र अभिवृद्धा अस्ति। एतेन कारणेनैव भारतस्य विषये अथ च संघस्य विषये तीव्रगत्या दुष्प्रचारः क्रियमाणः अस्ति। क्योंकि भारत, हिंदुस्तान, सनातन धर्म ये सब समानार्थी है और धर्म का उत्थान हो ये भगवान की इच्छा है, इसलिए हिंदुस्तान का उत्थान, भारत का उत्थान अवश्यंभावी है। ये योगी अरविंद ने बता के रखा है और वो हो रहा है। इसलिए फिर दुनिया में जो दुष्ट लोग हैं उनको जरा चिंता हो रही, तो भारत के बारे में, हिंदू के बारे में, संघ जैसे संगठनों के बारे में उल्टी सीधी बातों का प्रचार करना ये जरा तेजी से और बहुत एक योजना बनाकर मिलकर हो रहा है। पूर्व प्रधानमन्त्रिणः भारत रत्न समलंकृतस्य स्वर्गीयस्य अटल बिहारी वाजपेयी वर्यस्य जन्म शताब्दस्य अवसरे अटल फाउंडेशन इत्यनया संस्थया इंदौर नगरे 0 से शतक
एक शताब्दी अटल भारत की इत्याख्यः स्मरणोत्सवः आयोजितः। कार्यक्रमस्य शुभारम्भम् उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः, राज्यपालः मंगूभाई पटेलः, मुख्यमंत्री डॉक्टर मोहन यादवः च कृतवन्तः। समारोहं सम्बोधयता उपराष्ट्रपतिना सीपी राधाकृष्णन् वर्येण उक्तं यत् अटलवर्यः भारतीय राजनीतेः तादृशः शिखरपुरुषः आसीत् येन लोकतान्त्रिकमूल्येभ्यः राष्ट्रियैकतायै अथ समावेशी विकासाय च नूतन दिशा प्रदत्ता। राज्यपालः मंगूभाई पटेलः, मुख्यमंत्री डॉक्टर मोहन यादवः चापि अटल बिहारी वाजपेयी वर्यं प्रति श्रद्धाञ्जलिम् अर्पयन्तौ तदीयं योगदानं स्मृतवन्तौ। समारोहावधौ अटलवर्यस्य जीवनाद्धृताः वैचारिक्यः अथ सांस्कृतिकप्रस्तुतयः अपि तत्र सम्पन्नाः जाताः। ऋतुविज्ञान विभागेन पूर्ववर्तिने उत्तरप्रदेशाय बिहारराज्याय च घननीहारस्य अद्यतनीया सञ्चेतना प्रकाशिता। एतेन साकमेव ऋतुविज्ञान विभागेन 10 राज्येभ्यः पीतवर्णीया सञ्चेतना प्रकाशिता अस्ति। तत्रैव जम्मूकश्मीरे हिमपातः भवितुम् अर्हेत् अथ वृष्टेः अपि नारङ्गवर्णीया सञ्चेतना ऋतुविज्ञान विभागेन प्रकाशिता अस्ति। भारतीय महिला क्रिकेट प्रतियोगितायां भारतेन प्रथमायां T20 श्रृंखलायां श्रीलंका दलम् 8 स्तोभैः पराजितम्। 5 स्पर्धान्वितायाम् एतस्यां श्रृंखलायां 1-0 इत्याङ्कान्तरालेन भारतेन तावत् स्वकम् अग्रत्वम् अर्जितमस्ति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।